श्री हनुमान अष्टकम् वीरत्वमादिथरविं तमसा त्रिलोकी व्याप्ता भयं तदिह कोऽपि न हर्तुमीशः देवैः स्तुतस्तवममुच्य निवारिताभिर्जानाति को न भुवि सङ्कटमोचनं त्वाम् भ्रातुर्भयादवसदद्रिवरे कपीशः शापान्मुनेरधुवरं प्रतिवीक्ष्यमाणः आनीय तं त्वमकरोः प्रभुमार्तिहीनं जानाति को न भुवि सङ्कटमोचनं त्वां विज्ञापयन् जनकजास्तितिमीशवर्यं सीता विमार्गणपरस्य कपेर्गणस्य प्राणान् ररक्षित समुद्रतटस्थितस्य जानाति को न भुवि सङ्कटमोचनं त्वां शोकान्वितां जनकजां कृतवान् शोकां मुद्रां समर्प्य रघुनन्दननामयुक्तां हत्वा रिपो नरिपुरं हतवान् कृशानौ जानाति को न भुवि सङ्कटमोचनं त्वां श्रीलक्ष्मण निहतवान् युधि मेघनादो द्रोणाचलं त्वमुदपाटय औषधार्यम् आनीय तं विहितवान् सुमन्तमाशु जानाति को न भुवि सङ्कटमोचनं त्वां युद्धे दशास्य विहिते किल नागपाशैर्बद्धां विलोक्य पृतनां मुमुहे खरारिः आनीय नागभुजमाशु निवारिताभिर्जानाति को न भुवि सङ्कटमोचनं त्वां भ्रात्रान्वितं रघुवरं त्वहि लोकमेत्य देव्यै प्रदातुमनसं त्वहि रावणं त्वां सैन्यान्वितं निहतवान् नीलात्मजं द्राक् जानाति को न भुवि सङ्कटमोचनं त्वां वीरत्वया हि विहितं सुरसर्वकार्यं मत्सङ्कटं किमिह यत्त्वयकानहार्यम् एतद्विचार्य हरसङ्कटमाशु मे त्वां जानाति को न भुवि सङ्कटमोचनं त्वां रक्तवर्णो महाकायो रक्तलाङ्गुलवान् शुचिः हनुमान् दुष्टदलनः सदा विजयते तराम् हनुमदष्टकमे तदनुत्तमं सुकविभक्तसुधी तुलसीकृतं कपिलदेवबुधानुकृतं तथा सुरगिराभयदं सकलार्थदं वीरत्वमादिथरविं तमसा त्रिलोकी व्याप्ता भयं तदिह कोऽपि न हर्तुमीशः देवैः स्तुतस्तवममुच्य निवारिताभिर्जानाति को न भुवि सङ्कटमोचनं त्वां भ्रातुर्भयादवसदद्रिवरे कपीशः शापान्मुनेरधुवरं प्रतिवीक्ष्यमाणः आनीय तं त्वमकरोः प्रभुमार्तिहीनं जानाति को न भुवि सङ्कटमोचनं त्वां विज्ञापयन् जनकजास्तितिमीशवर्यं सीता विमार्गणपरस्य कपेर्गणस्य प्राणान् ररक्षित समुद्रतटस्थितस्य जानाति को न भुवि सङ्कटमोचनं त्वां शोकान्वितां जनकजां कृतवान् शोकां मुद्रां समर्प्य रघुनन्दननामयुक्तां हत्वा रिपो नरिपुरं हतवान् कृशानौ जानाति को न भुवि सङ्कटमोचनं त्वां
श्री लक्ष्मण निहतवान् युधि में घनादो द्रोणाचलं त्वमुदपाटय औषधार्यम् आनीय तम विहितवान् सुमन्तमाशु जानाति को न भुवि संकटमोचनं त्वाम् युद्धे दशास्य विहिते किल नागपाशैर् बद्धां विलोक्य पृतनां मुमुहे खरारिः आनीय नागभुजमाशु निवारिताभिर्जानाति को न भुवि संकटमोचनं त्वाम् भ्रात्रान्वितं रघुवरं त्वहि लोकमेत्य देव्यै प्रदातु मनसं त्वहि रावणं त्वाम् सैन्यान्वितं निहतवान् नीलात्मजं द्राक् जानाति को न भुवि संकटमोचनं त्वाम् वीर त्वया हि विहितं सुरसर्वकार्यं मत संकटं किमिह त्वयकानहार्यम् एतद् विचार्य हर संकटमाशु मे त्वम् जानाति को न भुवि संकटमोचनं त्वाम् रक्तवर्णो महाकायो रक्तलाङ्गुलवान् शुचिः हनुमान् दुष्टदलनः सदा विजयते तराम् हनुमदष्टकमे तदनुत्तमं सुकविभक्तसुधी तुलसीकृतं कपिलदेवबुधानुकृतं तथा सुरगिराभयदं सकलार्थदं वीरत्वमादिथरविं तमसा त्रिलोकी व्याप्ताभयं तदिह कोऽपि न हर्तुमीशः देवैः स्तुतस्तवममुच्य निवारिताभिर्जानाति को न भुवि संकटमोचनं त्वाम् भ्रातुर्भयादवसदद्रिवरे कपीशः शापान् मुनेरधुवरं प्रतिवीक्ष्यमाणः आनीय तं त्वमकरोः प्रभुमार्तिहीनं जानाति को न भुवि संकटमोचनं त्वाम् विज्ञापयन् जनकजास्तितिमीशवर्यम् सीता विमार्गणपरस्य कपेर्गणस्य प्राणान् ररक्षित समुद्रतटस्थितस्य जानाति को न भुवि संकटमोचनं त्वाम् शोकान्वितां जनकजां कृतवान् शोकां मुद्रां समर्प्य रघुनन्दन नामयुक्ताम् हत्वा रिपो नरिपुरं हतवान् कृशानौ जानाति को न भुवि संकटमोचनं त्वाम् श्रीलक्ष्मण निहतवान् युधि में घनादो द्रोणाचलं त्वमुदपाटय औषधार्यम् आनीय तं विहितवान् सुमन्तमाशु जानाति को न भुवि संकटमोचनं त्वाम् युद्धे दशास्य विहिते किल नागपाशैर् बद्धां विलोक्य पृतनां मुमुहे खरारिः आनीय नागभुजमाशु निवारिताभिर्जानाति को न भुवि संकटमोचनं त्वाम् भ्रात्रान्वितं रघुवरं त्वहि लोकमेत्य देव्यै प्रदातु मनसं त्वहि रावणं त्वाम् सैन्यान्वितं निहतवान् नीलात्मजं द्राक् जानाति को न भुवि संकटमोचनं त्वाम् वीर त्वया हि विहितं सुरसर्वकार्यम् मत संकटं किमिह त्वयकानहार्यम् एतद् विचार्य हर संकटमाशु मे त्वम् जानाति को न भुवि संकटमोचनं त्वाम् रक्तवर्णो महाकायो रक्त
रक्तलाङ्गुलवान् शुचिः हनुमान् दुष्टदलनः सदा विजयते तराम् हनुमदष्टकमे तदनुत्तमं सुकविभक्तसुधी तुलसीकृतं कपिलदेवबुधानुकृतं तथा सुरगिराभयदं सकलार्थदं वीरत्वमादिथरविं तमसा त्रिलोकी व्याप्ताभयं तदिह कोऽपि न हर्तुमीशः देवैः स्तुतस्तवममुच्य निवारिताभिर्जानाति को न भुवि सङ्कटमोचनं त्वां भ्रातुर्भयादवसदद्रिवरे कपीशः शापान्मुनेरधुवरं प्रतिवीक्ष्यमाणः आनीयतं त्वमकरोः प्रभुमार्तिहीनं जानाति को न भुवि सङ्कटमोचनं त्वां विज्ञापयन् जनकजा स्थितिमीशवर्यं सीताविमार्गणपरस्य कपेर्गणस्य प्राणान् ररक्षितसमुद्रतटस्थितस्य जानाति को न भुवि सङ्कटमोचनं त्वां शोकान्वितां जनकजां कृतवान् शोकां मुद्रां समर्प्य रघुनन्दननामयुक्तां हत्वा रिपो नरिपुरं हतवान् कृशानौ जानाति को न भुवि सङ्कटमोचनं त्वां श्रीलक्ष्मण निहतवान् युधि मेघनादो द्रोणाचलं त्वमुदपाटय औषधार्यम् आनीयतं विहितवान् सुमन्तमाशु जानाति को न भुवि सङ्कटमोचनं त्वां युद्धे दशास्य विहिते किल नागपाशैर्बद्धां विलोक्य पृतनां मुमुहे खरारिः आनीय नागभुजमाशु निवारिताभिर्जानाति को न भुवि सङ्कटमोचनं त्वां भ्रात्रान्वितं रघुवरं त्वहि लोकमेत्य देव्यै प्रदातुमनसं त्वहि रावणं त्वां सैन्यान्वितं निहतवान् नीलात्मजं द्राक् जानाति को न भुवि सङ्कटमोचनं त्वां वीर त्वया हि विहितं सुरसर्वकार्यं मत्सङ्कटं किमिह यत्त्वयकानहार्यम् एतद्विचार्य हरसङ्कटमाशु मे त्वां जानाति को न भुवि सङ्कटमोचनं त्वां रक्तवर्णो महाकायो रक्तलाङ्गुलवान् शुचिः हनुमान् दुष्टदलनः सदा विजयते तराम् हनुमदष्टकमे तदनुत्तमं सुकविभक्तसुधी तुलसीकृतं कपिलदेवबुधानुकृतं तथा सुरगिराभयदं सकलार्थदं वीरत्वमादिथरविं तमसा त्रिलोकी व्याप्ताभयं तदिह कोऽपि न हर्तुमीशः देवैः स्तुतस्तवममुच्य निवारिताभिर्जानाति को न भुवि सङ्कटमोचनं त्वां भ्रातुर्भयादवसदद्रिवरे कपीशः शापान्मुनेरधुवरं प्रतिवीक्ष्यमाणः आनीयतं त्वमकरोः प्रभुमार्तिहीनं जानाति को न भुवि सङ्कटमोचनं त्वां विज्ञापयन् जनकजा स्थितिमीशवर्यं सीताविमार्गणपरस्य कपेर्गणस्य प्राणान् ररक्षितसमुद्रतटस्थितस्य
जानाति को न भुवि सङ्कटमोचनं त्वां शोकान्वितां जनकजां कृतवान् शोकां मुद्रां समर्प्य रघुनन्दननामयुक्तां हत्वा रिपो नरिपुरं हतवान् कृशानौ जानाति को न भुवि सङ्कटमोचनं त्वां श्रीलक्ष्मण निहतवान् युधि मेघनादो द्रोणाचलं त्वमुदपाटय औषधार्यम् आनीय तं विहितवान् सुमन्तमाशु जानाति को न भुवि सङ्कटमोचनं त्वां युद्धे दशास्य विहिते किल नागपाशैर्बद्धां विलोक्य पृतनां मुमुहे खरारिः आनीय नागभुजमाशु निवारिताभिर्जानाति को न भुवि सङ्कटमोचनं त्वां भ्रात्रान्वितं रघुवरं त्वहि लोकमेत्य देव्यै प्रदातुमनसं त्वहि रावणं त्वां सैन्यान्वितं निहतवान् नीलात्मजं जानाति को न भुवि सङ्कटमोचनं त्वां वीर त्वया हि विहितं सुरसर्वकार्यं मत्सङ्कटं किमिह त्वयकानहार्यम् एतद्विचार्य हरसङ्कटमाशु मे त्वां जानाति को न भुवि सङ्कटमोचनं त्वां रक्तवर्णो महाकायो रक्तलाङ्गुलवान् शुचिः हनुमान् दुष्टदलनः सदा विजयते तराम् हनुमदष्टकमे तदनुत्तमं सुकविभक्तसुधी तुलसीकृतं कपिलदेवबुधानुकृतं तथा सुरगिराभयदं सकलार्थदं वीरत्वमादिथरविं तमसा त्रिलोकी व्याप्ता भयं तदिह कोऽपि न हर्तुमीशः देवैः स्तुतस्तव ममुच्य निवारिताभिर्जानाति को न भुवि सङ्कटमोचनं त्वां भ्रातुर्भयादवसदद्रिवरे कपीशः शापान्मुनेरधुवरं प्रतिवीक्ष्यमाणः आनीय तं त्वमकरोः प्रभुमार्तिहीनं जानाति को न भुवि सङ्कटमोचनं त्वां विज्ञापयन् जनकजास्थितिमीशवर्यं सीताविमार्गणपरस्य कपेर्गणस्य प्राणान् ररक्षितसमुद्रतटस्थितस्य जानाति को न भुवि सङ्कटमोचनं त्वां शोकान्वितां जनकजां कृतवान् शोकां मुद्रां समर्प्य रघुनन्दननामयुक्तां हत्वा रिपो नरिपुरं हतवान् कृशानौ जानाति को न भुवि सङ्कटमोचनं त्वां श्रीलक्ष्मण निहतवान् युधि मेघनादो द्रोणाचलं त्वमुदपाटय औषधार्यम् आनीय तं विहितवान् सुमन्तमाशु जानाति को न भुवि सङ्कटमोचनं त्वां युद्धे दशास्य विहिते किल नागपाशैर्बद्धां विलोक्य पृतनां मुमुहे खरारिः आनीय नागभुजमाशु निवारिताभिर्जानाति को न भुवि सङ्कटमोचनं त्वां भ्रात्रान्वितं रघुवरं त्वहि लोकमेत्य देव्यै प्रदातुमनसं त्वहि रावणं त्वां सैन्यान्वितं निहतवान् नीलात्मजं जानाति को न भुवि सङ्कटमोचनं त्वां
वीर त्वया हि विहितं सुरसर्वकार्यं मत्सङ्कटं किमिह यत्त्वयकानहार्यम् एतद्विचार्य हरसङ्कटमाशु मे त्वां जानाति को न भुवि सङ्कटमोचनं त्वां रक्तवर्णो महाकायो रक्तलाङ्गुलवान् शुचिः हनुमान् दुष्टदलनः सदा विजयते तराम् हनुमदष्टकमे तदनुत्तमं सुकविभक्तसुधी तुलसीकृतं कपिलदेवबुधानुकृतं तथा सुरगिराभयदं सकलार्थदं वीरत्वमादिथरविं तमसा त्रिलोकी व्याप्ताभयं तदिह कोऽपि न हर्तुमीशः देवैः स्तुतस्तवममुच्य निवारिताभिर्जानाति को न भुवि सङ्कटमोचनं त्वां प्रातुर्भयादवसदद्रिवरे कपीशः शापान्मुनेरधुवरं प्रतिवीक्ष्यमाणः आनीय तं त्वमकरोः प्रभुमार्तिहीनं जानाति को न भुवि सङ्कटमोचनं त्वां विज्ञापयन् जनकजा स्थितिमीशवर्यं सीताविमार्गणपरस्य कपेर्गणस्य प्राणान् ररक्षितसमुद्रतटस्थितस्य जानाति को न भुवि सङ्कटमोचनं त्वां शोकान्वितां जनकजां कृतवान् शोकां मुद्रां समर्प्य रघुनन्दननामयुक्तां हत्वा रिपो नरिपुरं हतवान् कृशानौ जानाति को न भुवि सङ्कटमोचनं त्वां श्रीलक्ष्मण निहतवान् युधि मेघनादो द्रोणाचलं त्वमुदपाटय औषधार्यम् आनीय तं विहितवान् सुमन्तमाशु जानाति को न भुवि सङ्कटमोचनं त्वां युद्धे दशास्य विहिते किल नागपाशैर्बद्धां विलोक्य पृतनां मुमुहे खरारिः आनीय नागभुजमाशु निवारिताभिर्जानाति को न भुवि सङ्कटमोचनं त्वां भ्रात्रान्वितं रघुवरं त्वहि लोकमेत्य देव्यै प्रदातुमनसं त्वहि रावणं त्वां सैन्यान्वितं निहतवान् नीलात्मजं द्राक् जानाति को न भुवि सङ्कटमोचनं त्वां वीर त्वया हि विहितं सुरसर्वकार्यं मत्सङ्कटं किमिह यत्त्वयकानहार्यम् एतद्विचार्य हरसङ्कटमाशु मे त्वां जानाति को न भुवि सङ्कटमोचनं त्वां रक्तवर्णो महाकायो रक्तलाङ्गुलवान् शुचिः हनुमान् दुष्टदलनः सदा विजयते तराम् हनुमदष्टकमे तदनुत्तमं सुकविभक्तसुधी तुलसीकृतं कपिलदेवबुधानुकृतं तथा सुरगिराभयदं सकलार्थदं वीरत्वमादिथरविं तमसा त्रिलोकी व्याप्ताभयं तदिह कोऽपि न हर्तुमीशः देवैः स्तुतस्तवममुच्य निवारिताभिर्जानाति को न भुवि सङ्कटमोचनं त्वां प्रातुर्भयादवसदद्रिवरे कपीशः शापान्मुनेरधुवरं प्रतिवीक्ष्यमाणः आनीय तं त्वमकरोः प्रभुमार्तिहीनं
जानाति को न भुवि सङ्कटमोचनं त्वां विज्ञापयन् जनकजास्तितिमीशवर्यं सीताविमार्गणपरस्य कपेर्गणस्य प्राणान् ररक्षित समुद्रतटस्थितस्य जानाति को न भुवि सङ्कटमोचनं त्वां शोकान्वितां जनकजां कृतवान् शोकां मुद्रां समर्प्य रघुनन्दननामयुक्तां हत्वा रिपो नरिपुरं हतवान् कृशानौ जानाति को न भुवि सङ्कटमोचनं त्वां श्रीलक्ष्मण निहतवान् युधि मेघनादो द्रोणाचलं त्वमुदपाटय औषधार्यम् आनीय तं विहितवान् सुमन्तमाशु जानाति को न भुवि सङ्कटमोचनं त्वां युद्धे दशास्य विहिते किल नागपाशैर्बद्धां विलोक्य पृतनां मुमुहे खरारिः आनीय नागभुजमाशु निवारिताभिर्जानाति को न भुवि सङ्कटमोचनं त्वां भ्रात्रान्वितं रघुवरं त्वहि लोकमेत्य देव्यै प्रदातुमनसं त्वहि रावणं त्वां सैन्यान्वितं निहतवान् नीलात्मजं द्राक् जानाति को न भुवि सङ्कटमोचनं त्वां वीर त्वया हि विहितं सुरसर्वकार्यं मत्सङ्कटं किमिह यत्त्वयकानहार्यम् एतद्विचार्य हर सङ्कटमाशु मे त्वां जानाति को न भुवि सङ्कटमोचनं त्वां रक्तवर्णो महाकायो रक्तलाङ्गुलवान् शुचिः हनुमान् दुष्टदलनः सदा विजयते तराम् हनुमदष्टकमे तदनुत्तमं सुकविभक्तसुधी तुलसीकृतं कपिलदेवबुधानुकृतं तथा सुरगिराभयदं सकलार्थदं वीरत्वमादिथरविं तमसा त्रिलोकी व्याप्ताभयं तदिह कोऽपि न हर्तुमीशः देवैः स्तुतस्तवममुच्य निवारिताभिर्जानाति को न भुवि सङ्कटमोचनं त्वां भ्रातुर्भयादवसदद्रिवरे कपीशः शापान्मुनेरधुवरं प्रतिवीक्ष्यमाणः आनीय तं त्वमकरोः प्रभुमार्तिहीनं जानाति को न भुवि सङ्कटमोचनं त्वां विज्ञापयन् जनकजास्तितिमीशवर्यं सीताविमार्गणपरस्य कपेर्गणस्य प्राणान् ररक्षित समुद्रतटस्थितस्य जानाति को न भुवि सङ्कटमोचनं त्वां शोकान्वितां जनकजां कृतवान् शोकां मुद्रां समर्प्य रघुनन्दननामयुक्तां हत्वा रिपो नरिपुरं हतवान् कृशानौ जानाति को न भुवि सङ्कटमोचनं त्वां श्रीलक्ष्मण निहतवान् युधि मेघनादो द्रोणाचलं त्वमुदपाटय औषधार्यम् आनीय तं विहितवान् सुमन्तमाशु जानाति को न भुवि सङ्कटमोचनं त्वां युद्धे दशास्य विहिते किल नागपाशैर्बद्धां विलोक्य पृतनां मुमुहे खरारिः आनीय नागभुजमाशु निवारिताभिर्जानाति को न भुवि सङ्कटमोचनं त्वां
भ्रात्रान्वितं रघुवरं त्वहि लोकमेत्य देव्यै प्रदातुमनसं त्वहि रावणं त्वां सैन्यान्वितं निहतवान् नीलात्मजं जानाति को न भुवि संकटमोचनं त्वां वीर त्वया हि विहितं सुरसर्वकार्यं मत संकटं किमिह त्वयकानहार्यम् एतद् विचार्य हर संकटमाशु मे त्वां जानाति को न भुवि संकटमोचनं त्वां रक्तवर्णो महाकायो रक्तलाङ्गुलवान् शुचिः हनुमान् दुष्टदलनः सदा विजयते तराम् हनुमदष्टकमे तदनुत्तमं सुकविभक्तसुधी तुलसीकृतं कपिलदेवबुधानुकृतं तथा सुरगिराभयदं सकलार्थदं वीर त्वमादिथरविं तमसा त्रिलोकी व्याप्ता भयं तदिह कोऽपि न हर्तुमीशः देवः स्तुतस्तवममुच्य निवारिताभिर्जानाति को न भुवि संकटमोचनं त्वां भ्रातुर्भयादवसदद्रिवरे कपीशः शापान् मुनेरधुवरं प्रतिवीक्ष्यमाणः आनीय तं त्वमकरोः प्रभुमार्तिहीनं जानाति को न भुवि संकटमोचनं त्वां विज्ञापयन् जनकजास्थितिमीशवर्यं सीताविमार्गणपरस्य कपेर्गणस्य प्राणान् ररक्षितसमुद्रतटस्थितस्य जानाति को न भुवि संकटमोचनं त्वां शोकान्वितां जनकजां कृतवान् शोकां मुद्रां समर्प्य रघुनन्दननामयुक्तां हत्वा रिपो नरिपुरं हतवान् कृशानौ जानाति को न भुवि संकटमोचनं त्वां श्रीलक्ष्मण निहतवान् युधि मेघनादो द्रोणाचलं त्वमुदपाटय औषधार्यम् आनीय तं विहितवान् सुमन्तमाशु जानाति को न भुवि संकटमोचनं त्वां युद्धे दशास्य विहिते किल नागपाशैर्बद्धां विलोक्य पृतनां मुमुहे खरारिः आनीय नागभुजमाशु निवारिताभिर्जानाति को न भुवि संकटमोचनं त्वां भ्रात्रान्वितं रघुवरं त्वहि लोकमेत्य देव्यै प्रदातुमनसं त्वहि रावणं त्वां सैन्यान्वितं निहतवान् नीलात्मजं जानाति को न भुवि संकटमोचनं त्वां वीर त्वया हि विहितं सुरसर्वकार्यं मत संकटं किमिह त्वयकानहार्यम् एतद् विचार्य हर संकटमाशु मे त्वां जानाति को न भुवि संकटमोचनं त्वां रक्तवर्णो महाकायो रक्तलाङ्गुलवान् शुचिः हनुमान् दुष्टदलनः सदा विजयते तराम् हनुमदष्टकमे तदनुत्तमं सुकविभक्तसुधी तुलसीकृतं कपिलदेवबुधानुकृतं तथा सुरगिराभयदं सकलार्थदं वीर त्वमादिथरविं तमसा त्रिलोकी व्याप्ता भयं तदिह कोऽपि न हर्तुमीशः देवः स्तुतस्तवममुच्य निवारिताभिर्जानाति
जानाति को न भुवि सङ्कटमोचनं त्वां भ्रातुर्भयादवसदद्रिवरे कपीशः शापान्मुनेरधुवरं प्रतिवीक्ष्यमाणः आनीय तं त्वमकरोः प्रभुमार्तिहीनं जानाति को न भुवि सङ्कटमोचनं त्वां विज्ञापयन् जनकजास्थितिमीशवर्यं सीताविमार्गणपरस्य कपेर्गणस्य प्राणान् ररक्षितसमुद्रतटस्थितस्य जानाति को न भुवि सङ्कटमोचनं त्वां शोकान्वितां जनकजां कृतवान् शोकां मुद्रां समर्प्य रघुनन्दननामयुक्तां हत्वा रिपो नरिपुरं हतवान् कृशानौ जानाति को न भुवि सङ्कटमोचनं त्वां श्रीलक्ष्मण निहतवान् युधि मेघनादो द्रोणाचलं त्वमुदपाटय औषधार्यम् आनीय तं विहितवान् सुमन्तमाशु जानाति को न भुवि सङ्कटमोचनं त्वां युद्धे दशास्य विहिते किल नागपाशैर्बद्धां विलोक्य पृतनां मुमुहे खरारिः आनीय नागभुजमाशु निवारिताभिर्जानाति को न भुवि सङ्कटमोचनं त्वां भ्रात्रान्वितं रघुवरं त्वहि लोकमेत्य देव्यै प्रदातुमनसं त्वहि रावणं त्वां सैन्यान्वितं निहतवान् नीलात्मजं द्राक् जानाति को न भुवि सङ्कटमोचनं त्वां वीर त्वया हि विहितं सुरसर्वकार्यं मत्सङ्कटं किमिह त्वयकानहार्यम् एतद्विचार्य हरसङ्कटमाशु मे त्वां जानाति को न भुवि सङ्कटमोचनं त्वां रक्तवर्णो महाकायो रक्तलाङ्गुलवान् शुचिः हनुमान् दुष्टदलनः सदा विजयते तराम् हनुमदष्टकमे तदनुत्तमं सुकविभक्तसुधी तुलसीकृतं कपिलदेवबुधानुकृतं तथा सुरगिराभयदं सकलार्थदं वीरत्वमादिथरविं तमसा त्रिलोकी व्याप्ताभयं तदिह कोऽपि न हर्तुमीशः देवैः स्तुतस्तव ममुच्य निवारिताभिर्जानाति को न भुवि सङ्कटमोचनं त्वां भ्रातुर्भयादवसदद्रिवरे कपीशः शापान्मुनेरधुवरं प्रतिवीक्ष्यमाणः आनीय तं त्वमकरोः प्रभुमार्तिहीनं जानाति को न भुवि सङ्कटमोचनं त्वां विज्ञापयन् जनकजास्थितिमीशवर्यं सीताविमार्गणपरस्य कपेर्गणस्य प्राणान् ररक्षितसमुद्रतटस्थितस्य जानाति को न भुवि सङ्कटमोचनं त्वां शोकान्वितां जनकजां कृतवान् शोकां मुद्रां समर्प्य रघुनन्दननामयुक्तां हत्वा रिपो नरिपुरं हतवान् कृशानौ जानाति को न भुवि सङ्कटमोचनं त्वां श्रीलक्ष्मण निहतवान् युधि मेघनादो द्रोणाचलं त्वमुदपाटय औषधार्यम् आनीय तं विहितवान् सुमन्तमाशु जानाति को न भुवि सङ्कटमोचनं त्वां
युद्धे दशास्य विहिते किल नागपाशैर्बद्धां विलोक्य पृतनां मुमुहे खरारिः आनीय नागभुजमाशु निवारिताभिर्जानाति को न भुवि सङ्कटमोचनं त्वां भ्रात्रान्वितं रघुवरं त्वहि लोकमेत्य देव्यै प्रदातु मनसं त्वहि रावणं त्वां सैन्यान्वितं निहतवान् नीलात्मजं द्राक् जानाति को न भुवि सङ्कटमोचनं त्वां वीर त्वया हि विहितं सुरसर्वकार्यं मत्सङ्कटं किमिह त्वयकानहार्यम् एतद्विचार्य हरसङ्कटमाशु मे त्वां जानाति को न भुवि सङ्कटमोचनं त्वां रक्तवर्णो महाकायो रक्तलाङ्गुलवान् शुचिः हनुमान् दुष्टदलनः सदा विजयते तराम् हनुमदष्टकमे तदनुत्तमं सुकविभक्तसुधी तुलसीकृतं कपिलदेवबुधानुकृतं तथा सुरगिराभयदं सकलार्थदं वीरत्वमादिथरविं तमसा त्रिलोकी व्याप्ताभयं तदिह कोऽपि न हर्तुमीशः देवैः स्तुतस्तवममुच्य निवारिताभिर्जानाति को न भुवि सङ्कटमोचनं त्वां भ्रातुर्भयादवसदद्रिवरे कपीशः शापान् मुनेरधुवरं प्रतिवीक्ष्यमाणः आनीयतं त्वमकरोः प्रभुमार्तिहीनं जानाति को न भुवि सङ्कटमोचनं त्वां विज्ञापयन् जनकजास्थितिमीशवर्यं सीता विमार्गणपरस्य कपेर्गणस्य प्राणान् ररक्षित समुद्रतटस्थितस्य जानाति को न भुवि सङ्कटमोचनं त्वां शोकान्वितां जनकजां कृतवान् शोकां मुद्रां समर्प्य रघुनन्दननामयुक्तां हत्वा रिपो नरिपुरं हतवान् कृशानौ जानाति को न भुवि सङ्कटमोचनं त्वां श्रीलक्ष्मण निहतवान् युधि मेघनादो द्रोणाचलं त्वमुदपाटय औषधार्यम् आनीयतं विहितवान् सुमन्तमाशु जानाति को न भुवि सङ्कटमोचनं त्वां युद्धे दशास्य विहिते किल नागपाशैर्बद्धां विलोक्य पृतनां मुमुहे खरारिः आनीय नागभुजमाशु निवारिताभिर्जानाति को न भुवि सङ्कटमोचनं त्वां भ्रात्रान्वितं रघुवरं त्वहि लोकमेत्य देव्यै प्रदातु मनसं त्वहि रावणं त्वां सैन्यान्वितं निहतवान् नीलात्मजं द्राक् जानाति को न भुवि सङ्कटमोचनं त्वां वीर त्वया हि विहितं सुरसर्वकार्यं मत्सङ्कटं किमिह त्वयकानहार्यम् एतद्विचार्य हरसङ्कटमाशु मे त्वां जानाति को न भुवि सङ्कटमोचनं त्वां रक्तवर्णो महाकायो रक्तलाङ्गुलवान् शुचिः हनुमान् दुष्टदलनः सदा विजयते तराम् हनुमदष्टकमे तदनुत्तमं सुकविभक्तसुधी तुलसीकृतं कपिलदेवबुधानुकृतं
कृतं तथा सुरगिराभयदं सकलार्थदं वीरत्वमादिथरविं तमसा त्रिलोकी व्याप्ताभयं तदिह कोऽपि न हर्तुमीशः देवैः स्तुतस्तवममुच्य निवारिताभिर्जानाति को न भुवि सङ्कटमोचनं त्वां भ्रातुर्भयादवसदद्रिवरे कपीशः शापान्मुनेरधुवरं प्रतिवीक्ष्यमाणः आनीयतं त्वमकरोः प्रभुमार्तिहीनं जानाति को न भुवि सङ्कटमोचनं त्वां विज्ञापयन् जनकजा स्थितिमीशवर्यं सीताविमार्गणपरस्य कपेर्गणस्य प्राणान् ररक्षितसमुद्रतटस्थितस्य जानाति को न भुवि सङ्कटमोचनं त्वां शोकान्वितां जनकजां कृतवान् शोकां मुद्रां समर्प्य रघुनन्दननामयुक्तां हत्वा रिपो नरिपुरं हतवान् कृशानौ जानाति को न भुवि सङ्कटमोचनं त्वां श्रीलक्ष्मण निहतवान् युधि मेघनादो द्रोणाचलं त्वमुदपाटय औषधार्यम् आनीय तं विहितवान् सुमन्तमाशु जानाति को न भुवि सङ्कटमोचनं त्वां युद्धे दशास्य विहिते किल नागपाशैर्बद्धां विलोक्य पृतनां मुमुहे खरारिः आनीय नागभुजमाशु निवारिताभिर्जानाति को न भुवि सङ्कटमोचनं त्वां भ्रात्रान्वितं रघुवरं त्वहि लोकमेत्य देव्यै प्रदातुमनसं त्वहि रावणं त्वां सैन्यान्वितं निहतवान् नीलात्मजं द्राक् जानाति को न भुवि सङ्कटमोचनं त्वां वीर त्वया हि विहितं सुरसर्वकार्यं मत्सङ्कटं किमिह यत्त्वयकानहार्यम् एतद्विचार्य हरसङ्कटमाशु मे त्वां जानाति को न भुवि सङ्कटमोचनं त्वां रक्तवर्णो महाकायो रक्तलाङ्गुलवान् शुचिः हनुमान् दुष्टदलनः सदा विजयते तराम् हनुमदष्टकमेतदनुत्तमं सुकविभक्तसुधी तुलसीकृतं कपिलदेवबुधानुकृतं तथा सुरगिराभयदं सकलार्थदं वीरत्वमादिथरविं तमसा त्रिलोकी व्याप्ताभयं तदिह कोऽपि न हर्तुमीशः देवैः स्तुतस्तवममुच्य निवारिताभिर्जानाति को न भुवि सङ्कटमोचनं त्वां भ्रातुर्भयादवसदद्रिवरे कपीशः शापान्मुनेरधुवरं प्रतिवीक्ष्यमाणः आनीय तं त्वमकरोः प्रभुमार्तिहीनं जानाति को न भुवि सङ्कटमोचनं त्वां विज्ञापयन् जनकजा स्थितिमीशवर्यं सीताविमार्गणपरस्य कपेर्गणस्य प्राणान् ररक्षितसमुद्रतटस्थितस्य जानाति को न भुवि सङ्कटमोचनं त्वां शोकान्वितां जनकजां कृतवान् शोकां मुद्रां समर्प्य रघुनन्दननामयुक्तां हत्वा रिपो नरिपुरं हतवान् कृशानौ जानाति को न भुवि सङ्कटमोचनं त्वां
श्रीलक्ष्मण निहतवान् युधि मेघनादो द्रोणाचलं त्वमुदपाटय औषधार्यम् आनीय तं विहितवान् सुमन्तमाशु जानाति को न भुवि संकटमोचनं त्वां युद्धे दशास्य विहिते किल नागपाशैर्बद्धां विलोक्य पृतनां मुमुहे खरारिः आनीय नागभुजमाशु निवारिताभिर्जानाति को न भुवि संकटमोचनं त्वां भ्रात्रान्वितं रघुवरं त्वहि लोकमेत्य देव्यै प्रदातुमनसं त्वहि रावणं त्वां सैन्यान्वितं निहतवान् नीलात्मजं जानाति को न भुवि संकटमोचनं त्वां वीर त्वया हि विहितं सुरसर्वकार्यम् मत संकटं किमिह त्वयकानहार्यम् एतद् विचार्य हर संकटमाशु मे त्वं जानाति को न भुवि संकटमोचनं त्वां रक्तवर्णो महाकायो रक्तलाङ्गुलवान् शुचिः हनुमान् दुष्टदलनः सदा विजयते तराम् हनुमदष्टकमे तदनुत्तमं सुकविभक्तसुधी तुलसीकृतं कपिलदेवबुधानुकृतं तथा सुरगिराभयदं सकलार्थदं वीरत्वमादिथरविं तमसा त्रिलोकी व्याप्ताभयं तदिह कोऽपि न हर्तुमीशः देवैः स्तुतस्तवममुच्य निवारिताभिर्जानाति को न भुवि संकटमोचनं त्वां भ्रातुर्भयादवसदद्रिवरे कपीशः शापान्मुनेरधुवरं प्रतिवीक्ष्यमाणः आनीय तं त्वमकरोः प्रभुमार्तिहीनम् जानाति को न भुवि संकटमोचनं त्वां विज्ञापयन् जनकजास्थितिमीशवर्यं सीता विमार्गणपरस्य कपेर्गणस्य प्राणान् ररक्षित समुद्रतटस्थितस्य जानाति को न भुवि संकटमोचनं त्वां शोकान्वितां जनकजां कृतवान् शोकां मुद्रां समर्प्य रघुनन्दन नामयुक्तां हत्वा रिपो नरिपुरं हतवान् कृशानौ जानाति को न भुवि संकटमोचनं त्वां श्रीलक्ष्मण निहतवान् युधि मेघनादो द्रोणाचलं त्वमुदपाटय औषधार्यम् आनीय तं विहितवान् सुमन्तमाशु जानाति को न भुवि संकटमोचनं त्वां युद्धे दशास्य विहिते किल नागपाशैर्बद्धां विलोक्य पृतनां मुमुहे खरारिः आनीय नागभुजमाशु निवारिताभिर्जानाति को न भुवि संकटमोचनं त्वां भ्रात्रान्वितं रघुवरं त्वहि लोकमेत्य देव्यै प्रदातुमनसं त्वहि रावणं त्वां सैन्यान्वितं निहतवान् नीलात्मजं जानाति को न भुवि संकटमोचनं त्वां वीर त्वया हि विहितं सुरसर्वकार्यम् मत संकटं किमिह त्वयकानहार्यम् एतद् विचार्य हर संकटमाशु मे त्वं जानाति को न भुवि संकटमोचनं त्वां रक्तवर्णो महाकायो रक्त
रक्तलाङ्गुलवान् शुचिः हनुमान् दुष्टदलनः सदा विजयते तराम् हनुमदष्टकमे तदनुत्तमं सुकविभक्तसुधी तुलसीकृतम् कपिलदेवबुधानुकृतं तथा सुरगिराभयदं सकलार्थदं वीरत्वमादिथरविं तमसा त्रिलोकी व्याप्ताभयं तदिह कोऽपि न हर्तुमीशः देवैः स्तुतस्तवममुच्य निवारिताभिर्जानाति को न भुवि सङ्कटमोचनं त्वां भ्रातुर्भयादवसदद्रिवरे कपीशः शापान्मुनेरधुवरं प्रतिवीक्ष्यमाणः आनीय तं त्वमकरोः प्रभुमार्तिहीनं जानाति को न भुवि सङ्कटमोचनं त्वां विज्ञापयन् जनकजा स्थितिमीशवर्यं सीताविमार्गणपरस्य कपेर्गणस्य प्राणान् ररक्षितसमुद्रतटस्थितस्य जानाति को न भुवि सङ्कटमोचनं त्वां शोकान्वितां जनकजां कृतवान् शोकां मुद्रां समर्प्य रघुनन्दननामयुक्तां हत्वा रिपो नरिपुरं हतवान् कृशानौ जानाति को न भुवि सङ्कटमोचनं त्वां श्रीलक्ष्मणनिहतवान् युधि मेघनादो द्रोणाचलं त्वमुदपाटय औषधार्यम् आनीय तं विहितवान् सुमन्तमाशु जानाति को न भुवि सङ्कटमोचनं त्वां युद्धे दशास्य विहिते किल नागपाशैर्बद्धां विलोक्य पृतनां मुमुहे खरारिः आनीय नागभुजमाशु निवारिताभिर्जानाति को न भुवि सङ्कटमोचनं त्वां भ्रात्रान्वितं रघुवरं त्वहि लोकमेत्य देव्यै प्रदातुमनसं त्वहि रावणं त्वां सैन्यान्वितं निहतवान् नीलात्मजं द्राक् जानाति को न भुवि सङ्कटमोचनं त्वां वीरत्वया हि विहितं सुरसर्वकार्यं मत्सङ्कटं किमिह यत्त्वयकानहार्यम् एतद्विचार्य हरसङ्कटमाशु मे त्वां जानाति को न भुवि सङ्कटमोचनं त्वां रक्तवर्णो महाकायो रक्तलाङ्गुलवान् शुचिः हनुमान् दुष्टदलनः सदा विजयते तराम् हनुमदष्टकमे तदनुत्तमं सुकविभक्तसुधी तुलसीकृतं कपिलदेवबुधानुकृतं तथा सुरगिराभयदं सकलार्थदं वीरत्वमादिथरविं तमसा त्रिलोकी व्याप्ताभयं तदिह कोऽपि न हर्तुमीशः देवैः स्तुतस्तवममुच्य निवारिताभिर्जानाति को न भुवि सङ्कटमोचनं त्वां भ्रातुर्भयादवसदद्रिवरे कपीशः शापान्मुनेरधुवरं प्रतिवीक्ष्यमाणः आनीय तं त्वमकरोः प्रभुमार्तिहीनं जानाति को न भुवि सङ्कटमोचनं त्वां विज्ञापयन् जनकजा स्थितिमीशवर्यं सीताविमार्गणपरस्य कपेर्गणस्य प्राणान् ररक्षितसमुद्रतटस्थितस्य
जानाति को न भुवि सङ्कटमोचनं त्वां शोकान्वितां जनकजां कृतवान् शोकां मुद्रां समर्प्य रघुनन्दननामयुक्तां हत्वा रिपो नरिपुरं हतवान् कृशानौ जानाति को न भुवि सङ्कटमोचनं त्वां श्रीलक्ष्मण निहतवान् युधि मेघनादो द्रोणाचलं त्वमुदपाटय औषधार्यम् आनीय तं विहितवान् सुमन्तमाशु जानाति को न भुवि सङ्कटमोचनं त्वां युद्धे दशास्य विहिते किल नागपाशैर्बद्धां विलोक्य पृतनां मुमुहे खरारिः आनीय नागभुजमाशु निवारिताभिर्जानाति को न भुवि सङ्कटमोचनं त्वां भ्रात्रान्वितं रघुवरं त्वहि लोकमेत्य देव्यै प्रदातु मनसं त्वहि रावणं त्वां सैन्यान्वितं निहतवान् नीलात्मजं द्राक् जानाति को न भुवि सङ्कटमोचनं त्वां वीर त्वया हि विहितं सुरसर्वकार्यं मत्सङ्कटं किमिह यत्त्वयकानहार्यम् एतद्विचार्य हर सङ्कटमाशु मे त्वां जानाति को न भुवि सङ्कटमोचनं त्वां रक्तवर्णो महाकायो रक्तलाङ्गुलवान् शुचिः हनुमान् दुष्टदलनः सदा विजयते तराम् हनुमदष्टकमे तदनुत्तमं सुकविभक्तसुधी तुलसीकृतं कपिलदेवबुधानुकृतं तथा सुरगिराभयदं सकलार्थदम्।